भवतां परीक्षा अस्य मासस्य अन्तिमसप्ताहे इति मया चिन्तितं। पूर्वमेव कर्तव्यं चेत् क्रियते, न क्लेशः, मम न क्लेशः, किन्तु अन्तिमसप्ताहे इति मया चिन्तितम्। अस्य मासस्य अन्तिमसप्ताहे तर्हि 18तः एतन्मासपर्यन्तं कालः अस्ति अस्माकं यूनिट् टेस्ट् कर्तुं। यूनिट् टेस्ट् टैम् तथा अस्ति खलु, 18तः मासपर्यन्तमस्ति, तस्मात् अन्तिमसप्ताहे इति खलु। तत् पश्यामः, तावदभ्यन्तरे यावत् पाठ्यते तावत् मास्तु, किञ्चित् न्यूनीकुर्मः, पश्यामः। तत् प्रथमपरिच्छेदस्तु पूर्णतया भवत्येव। कर्मणि कुशलः इति समाप्तम्। तर्हि इदानीं लक्षणाया लक्षणं समाप्तं। मुख्यार्थभादे तद्युक्तः इत्यादि कारिकया लक्षणाया अर्थमुक्त्वा सोदाहरणं प्रदर्शितवान्। एवं भवति लक्षणावृत्तिः। तत्र पुनः लक्षणायाः संदिग्धं स्थानं किञ्चिदस्ति, कर्मणि कुशलः इत्यादि स्थानानि सन्ति, तत्र लक्षणा न भवति इत्यपि स्पष्टीकृतवान्। इतः परं तद्भेदानाः लक्षणायाः प्रकारान् वदति। प्रकाराः दर्पणग्रन्थे यथा उक्ता तथा कुत्रापि अन्यस्मिन् ग्रन्थे नास्ति, कस्मिंश्चित् शास्त्रेपि नास्ति। एवं रमणीयं विवरणं नास्ति। लक्षणावृत्तौ एष एव ग्रन्थः सुन्दरः ग्रन्थः। तद्भेदानाः मुख्यार्थस्येतराक्षेपः वाक्यार्थेन्मयसिद्धये स्यात् आत्मनोऽप्युपादानम् एषोपादानलक्षणः। वाक्यार्थे अन्वय सिद्धये मुख्यार्थस्य इतराक्षेपः स्यात् तथा तत्र आत्मनोऽप्युपादानं भवति चेत् उपादानलक्षणा इति उच्यते। लक्षणायाः प्रकाराः इत्थं भवन्ति। लक्षणा तस्य प्रथमं प्रकारद्वयं भवति। दर्पणकार एव कथयति, रूढिमूला प्रयोजनवती। इदानीं रूढिमूलायाम् उपादानलक्षण। उपादानलक्षण लक्षणलक्षणा इति भवति। अत्रापि अयमेव प्रकारः भवति, अग्रे पश्यामः। रूढिमूला प्रयोजनवती उपादानलक्षण लक्षणलक्षण। अन्ते अस्मिन् ग्रन्थे अन्ते लक्षणायाः 80 प्रकाराः भवन्ति। 80 प्रकाराः, प्रधानतया 16 प्रकाराः ते मुख्याः। अन्ते आहत्य 80 प्रकाराः पश्यामः। लक्षणायाः संसारः महान् अस्ति। लक्षणापरिवारः तो हि
पितामह प्रपितामह प्रप्रपितामह प्रप्रप्रप्रपितामह एवं गच्छति। कोऽपि लाभः नास्ति। 16 प्रकाराः पर्याप्ताः। ततः परं सः केवलं क्याल्कुलेशन् दर्शयति, उदाहरणं न प्रदर्शयति। 16 प्रकारपर्यन्तं क्याल्कुलेशन् दर्शयति, ते समीचीनाः भवन्ति। वाक्यार्थे उदाहरणं किम् अस्ति? श्वेतो धावति। वाक्यार्थे अन्वय सिद्धये मुख्यार्थः किं करोति? अन्यमर्थम् आक्षिपति। सत्यं। कलिङ्गसाहसिका इत्यादि तथा भवति खलु। वाक्यार्थे अन्वय संपादनार्थम् इतरस्य अर्थस्य आक्षेपः नाम बलात् स्वीकारः भवति। आक्षेपः नाम अत्र ऑब्जेक्शन इति न अर्थः। बलात् स्वीकारः, अध्याहारः भवति। तदा किं भवति? मुख्यः अर्थः बाध्यते इत्युच्यते खलु। अन्यस्य अर्थस्य स्वीकारात् परं मुख्यः अर्थः अपि तत्र अन्वयं प्राप्नोति। तत्र आत्मनः अपि उपादानं स्वीकारः भवति। आत्मनः नाम मुख्यार्थस्य। तस्मात् उपादानलक्षणा इति उच्यते। स्यादात्मनोऽप्युपादानम् एषोपादानलक्षणा इति उक्तवान्। उदाहरणे दृष्टे सति एतत् स्पष्टं भवति। उदाहरणमस्ति, रूढौ श्वेतो धावति। श्वेतो धावति इत्यत्र मुख्यः अर्थः भवति श्वेतवर्णः। श्वेतवर्णः धावति। श्वेतो धाव श्वेतवर्णः धावति वा? श्वेतवर्णः न धावति, श्वेतो धावति। तदा श्वेतवर्णवान् अश्वः धावति। वर्णस्य अश्वस्य च आधाराधेयभावसम्बन्धः कश्चन सम्बन्धस्तु अस्ति। स्वरूपसम्बन्धः इति वैयाकरणाः वदन्ति। कथञ्चित् वा भवति। आधेयभावसम्बन्धो भवति। वर्णवान् भवति अश्वः। तेन सम्बन्धेन वर्णशब्दः वर्णवन्तम् अश्वम् आक्षिपति। लक्ष्यार्थः लब्धः। इदानीं श्वेतवर्णवान् अश्वः धावति इति जातः। श्वेतवर्णवान् अश्वः धावति। इदानीं श्वेतवर्णरूपः मुख्यार्थः पूर्वं भग्नः आसीत्। मुख्यार्थबाधः जातः। अत एव अस्माभिः श्वेतवर्णवान् अश्वः स्वीकृतः। अश्वो धावति। श्वेतवर्णवान् अश्वो धावति। इदानीं यदा अश्वस्य धावनं समन्वयति, अश्वः धावनक्रियायाम् अन्वयं प्राप्नोति, तदा वाक्यं पूर्यते, वाक्यार्थः सिद्ध्यति। अश्वे धावति सति तदा अश्वस्थवर्णस्यापि धावनं सम्भवति खलु। अश्वः धावति चेत् तत्रतः वर्णः धावति खलु। श्वेतो धावति। तस्मात् मुख्यार्थः पूर्वं भज्यते, परं स्वीक्रियते। अन्यदुदाहरणं पश्यन्तु। कुन्ताः प्रविशन्ति।
कश्चन राजा आसीत्, तस्य गुप्तचराः रात्रिकाले आगत्य उक्तवन्तः तत्र सीमाप्रदेशे कुन्ताः प्रविशन्ति, कुन्ताः प्रविशन्तः सन्ति, भवान् जागरितो भव, सन्नद्धो भव युद्धार्थम् इति गुप्तचराः उक्तवन्तः। कुन्ताः प्रविशन्ति। कुन्तः शब्दस्य कः अर्थः? शूलः। शूलः कुन्तः इति उच्यते। शूलाः प्रविशन्ति इति मुख्यार्थः। शूलाः प्रविशन्ति तर्हि शूलाः जडपदार्थाः भवन्ति, जडत्वादेव प्रवेशनक्रियां न अर्हन्ति। प्रवेशनक्रिया केवलं चेतनधर्मः भवति, प्राणिधर्मः भवति, जडपदार्थस्य धर्मः न भवति। तस्मात् शूलाः धावन्ति इति, शूलाः प्रविशन्ति इत्याकारकः अर्थः न युज्यते वाक्ये। तस्मात् वाच्यार्थस्य अन्वयः न भवति, मुख्यार्थस्य भङ्गः भवति। तदा लक्ष्यार्थः स्वीक्रियते अस्माभिः। कुन्तधारिणः पुरुषाः सैनिकाः प्रविशन्ति। प्रयोजनमूलालक्षणा इति उच्यते। कुन्ताः प्रविशन्ति इति वाक्यप्रयोगे सति राजा ज्ञातवान्, ओ एवमस्ति इति ज्ञातवान्। शूलाः प्रविशन्ति इति अर्थं सः न गृहीतवान्। शूलधारिणः सैनिकाः प्रविशन्ति इति तु गृहीतवान्। यदा शूलाः प्रविशन्ति इति पूर्वं वाच्यार्थः उपस्थितः, तदा अयं शूलरूपवाच्यार्थः प्रवेशनक्रियायां योग्यताभावात् बाधितो जातः। मुख्यार्थः अस्माभिः त्यक्तः पूर्वं। लक्ष्यार्थः स्वीकृतः कुन्तधारी पुरुषः। यदा पुरुषः इति अर्थः स्वीकृतः तदा कुन्तधारी पुरुषाः प्रविशन्ति अर्थः सङ्गतः। इदानीं पश्यन्तु, यदा कुन्तधारिणः प्रविशन्ति तदा कुन्तः अपि प्रविशन्ति खलु। केवलं पुस्तकं विद्यालयं नागच्छति, पुस्तकधारी यदा गच्छति तदा तेन साकं गच्छति खलु। कुन्तं धृत्वा एव प्रविशति, तदा कुन्तः अपि प्रविशन्ति अन्तः, कुन्तः अपि प्रविष्टा भवन्ति। तस्मात् वाच्यार्थः पूर्वं भज्यते, ततः परं लक्ष्यार्थः स्वीक्रियते। लक्ष्यार्थस्य अन्वयः सम्भवति। लक्ष्यार्थे अन्वये प्राप्ते, लक्ष्यार्थे अन्वयं प्राप्ते सति पूर्वं भग्नस्य बाधितस्य वाच्यार्थस्यापि अन्वयः सम्भवति। उपादानम् आत्मनः पूर्वं बाधितस्य वाच्यार्थस्य पुनः उपादानं भवति। स्याद् आत्मनोऽप्युपादानम् एषोपादानलक्षणः। श्वेतो धावति इति रूढिमूल उपादानलक्षण। कुन्ताः प्रविशन्ति इति प्रयोजनवती उपादानलक्षण। स्पष्टमस्ति खलु। श्वेतो धावति इत्यत्र रूढिमूला इत्युच्यते। पूर्वं पूर्वकाले तादृशशब्दप्रयोगः आसीत्। इदानीं तथा प्रयोगः नास्ति, सम्प्रदायविच्छेदः अस्ति। अग्निर्माणवकः इत्यादि प्रयोगः अस्मिन् काले न क्रियते, पूर्वकाले आसीत्। इदानीं सत्यं मञ्चाः क्रोशन्ति, ईदृशम् उदाहरणम् इदानीं नास्ति।
लक्षणा प्रयोगाः वर्तन्ते, अन्यथा रूपाः प्रयोगाः वर्तन्ते। पूर्वकाले एवं श्वेतो धावति, श्वेतः कश्चन प्राणी गच्छति चेत् श्वेतो धावति इति प्रयोगः ग्रन्थतः लभ्यन्ते अस्माकम्। एवं श्वेतो धावति इति प्रयोगे श्वेतवर्णो धावति इति पूर्वं स्वीक्रियते, तदा श्वेतवर्णः धावनक्रियायां प्राणिधर्मत्वात् अन्वयं न प्राप्नोति, तदा मुख्यार्थः बाधितः इति भवति। तदा श्वेतवर्णवान् अश्वः अथवा अन्यः कोऽपि प्राणी स्वीक्रियते, धावनशीलः प्राणी, तदा श्वेतवर्णवान् अश्वः धावति इति भवति। अश्वः धावति, यदा अश्वः धावति तदा अश्वस्थः वर्णः अपि धावति, वर्णः अपि धावति। पूर्वं बाधितस्य वर्णरूपार्थस्य परम् अन्वयः सम्भवति। सत्यम्। कदाचित् किं जातं, पूर्वम् अहम् अत्र न ज्ञातवान्, अत्र सार्धषड्वादनकाले वा कदाचित् अहम् अत्र गङ्गातीरं गन्तुमुद्युक्तः अत्र। तदा तत्रत्यः मां स्थगितवान्, तस्य कार्यं सः कृतवान्, सेक्युरिटी कश्चन। किञ्चित् कालानन्तरं प्रकाशमहाराजः आगतवान्, तेन साकम् अहं प्रविष्टः। पूर्वं बाधितस्य मम परं प्रवेशः लब्धः। तथैव अत्र पूर्वं बाधितः अर्थः परं तेन साकम् अन्वयं प्राप्नोति। तस्मात् उपादानं पूर्वं तिरस्कृतस्य अर्थस्य परम् अन्येन अर्थेन साकम् उपादानं स्वीकारः भवति। उपादानलक्षण, एषोपादानलक्षण। मुख्यार्थः पूर्वं बाध्यते, बाधमानः सः मुख्यार्थः किं करोति, इतरम् अर्थम् आक्षिपति। मुख्यस्य अर्थस्य इतराक्षेपः, अर्थात् मुख्यार्थकर्तृकः इतराक्षेपः इत्यर्थः। सः मुख्यः वस्तुतः बाधितः अस्ति, इतरम् आक्षिपति, आक्षिप्तः अर्थः अन्वयं यदा प्राप्नुवन् तिष्ठति तदा एषः पूर्वं बाधितः अपि अन्वयं प्राप्नोति। कुन्ताः प्रविशन्ति, शूलाः प्रविशन्ति इति मुख्यार्थः। शूलः प्रवेशनक्रियां स्वयं नार्हति जडपदार्थत्वात्, किन्तु शूलरूपार्थः इतरम् अन्यम् अर्थम् आक्षिपति यदा, शूलधारी पुरुषरूपमर्थं यदा आक्षिपति तदा शूलधारी पुरुषः प्रवेशनक्रियायाम् अन्वयं प्राप्नोति। तथा अन्वये प्राप्ते सति पूर्वं बाधितः शूलः अपि प्रविशति, प्रवेशनक्रियां प्राप्नोति, अन्वयं प्राप्नोति। तस्मात् सः बाध्यते नाम अत्यन्तं बाध्यते इति न अर्थः, पुनः स्वीक्रियते, पुनः तस्य अन्वयः सम्भवति। उपादानलक्षणा, रूढिमूला उपादानलक्षणा भवति। श्वेतो धावति, प्रयोजनवती उपादानलक्षणा भवति। कुन्ताः प्रविशन्ति। प्रयोजनं किं, कुन्ताः प्रविशन्ति इत्यत्र किं प्रयोजनम्? दर्पणकारः सम्यक् न उक्तम्। पश्यामः, दर्पणकारेण किमपि सम्यक् न उक्तम् इति स्मरामि। रूढौ उपादानलक्षणा यथा श्वेतो धावति, प्रयोजने यथा कुन्ताः प्रविशन्ति, तथैव दत्तम्। अनयोर्हि श्वेतादिभिः कुन्तादिभिश्च अचेतनतया केवलैः धावनप्रवेशनक्रिययोः कर्तृतया अन्वयम् अलभमानैः
एतत् सिद्धये आत्मसंबंधिनो अश्वादयः पुरुषादयश्च आक्षिप्यन्ते। पूर्वत्र प्रयोजनाभावाद् रूढिः, उत्तरत्र तु कुन्तादीनाम् अतिगहनत्वं प्रयोजनम्। अनयोः नाम श्वेतोधावति पुनः कुन्ता प्रविशन्ति इति उदाहरणद्वये वाक्यद्वये कुन्तादिभिः अचेतनतया, कुन्तादयः ये सन्ति शूलादयः अचेतनतया अर्थात जडत्व कारणात्, चेतन रहितत्व कारणात् धावन क्रियायां प्रवेशन क्रियायांच अन्वयम् अलभमानै अन्वयम् अप्राप्नुवद्भिः जडत्वादेव। श्वेत शब्दः धावन क्रियायाम् अन्वयं न प्राप्नोति, पुनः कुन्त शब्दः प्रवेशन क्रियायाम् अन्वयं न प्राप्नोति। तदेव तेन युगपत् उक्तं, द्वयोः मेलनं कृत्वा उक्तमत्र। कुन्तादिभिश्च श्वेतादिभिः कुन्तादिभिश्च अचेतनतया अचेतनत्वात् अर्थात जड़पदार्थत्वात् धावन प्रवेशन क्रिययोः कर्तृतया अन्वयम् अलभमानै। धावन क्रियायां पुनः प्रवेशन क्रियायांच अन्वयम् अप्राप्नुवद्भिः कर्तृतया कर्तृत्वेन अन्वयम् अप्राप्नुवद्भिः। श्वेतो धावति इत्यत्र श्वेतवर्णः कर्तृत्वेन उच्यते वाक्ये, किन्तु कर्तृत्वेन अन्वयं प्राप्तुं तत्र योग्यता नास्ति। कर्तृतया कर्तृत्वेन अन्वयम् अलभमानैः अप्राप्नुवद्भिः तैः एतत् सिद्धये अर्थात् अन्वय सिद्धये अन्वयस्य सिद्ध्यर्थम् आत्मसंबन्धिनः स्वसंबन्धिनः अश्वादयः पुरुषादयश्च आक्षिप्यन्ते। श्वेत शब्दः किं करोति? अश्वमाक्षिपति। कुन्त शब्दः कुन्तधारी पुरुषमाक्षिपति। आत्मसंबन्धिनः अश्वादयः पुरुषादयश्च आक्षिप्यन्ते। पूर्वत्र अर्थात् श्वेतो धावति इत्युदाहरणे प्रयोजनाभावात् रूढिः, प्रयोजनं किमपि नास्ति, तस्मात् रूढिः। उत्तरत्र कुन्ताः प्रविशन्ति इति वाक्ये कुन्तादीनाम् अतिगहनत्वं प्रयोजनम्। प्रायः तदा मैक् मध्ये करेण्ट् नास्ति, केऽपि न श्रुतवन्तः। यदि अस्मादृशाः स्युः दर्पणकारस्य इदं न अङ्गीकुर्मः। कुन्तादीनाम् अतिगहनत्वं प्रयोजनम्। कुन्तादीनां गहनत्वं प्रतिपाद्य किं क्रियते त्वया? गहनत्वं नाम तेषाम् अत्यन्त किमुच्यते शार्प्नेस्, बहु शार्प् अस्ति इत्युक्ते खलु, चाकू बहु शार्प् अस्ति, बहु तीक्ष्णधारायुक्तमस्ति, तथा कुन्ताः तीक्ष्णधारायुक्ताः इति अर्थः। प्रयोजनं प्रयोजनं भवति वा? कुन्तानां तीक्ष्णत्वं प्रतिपाद्य त्वया किं क्रियते? दर्पणकार कुत्र? स्वर्गलोके। स्वर्गलोके बृहस्पतेः गोष्ठी चलति, शास्त्रवाक्यार्थगोष्ठी चलति, तत्र अयं गेट् कीपर् वा एवमपि अस्ति, दर्पणकार न स्मर्यते इदानीं। तत्र यानानि आगच्छन्ति, तत्र एषः विसिल् स्वीकृत्य पिर् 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 इति करोति। तावदेव कार्यं। बृहस्पतेः गोष्ठ्यां तत्र वाक्यार्थं श्रोतुमपि अस्य नास्ति अर्थः। अप्पय्य दीक्षितादय तावदेव कार्यम्।
पाणिनि प्रवृत्तया एव टी सप्लाई कुर्वन्ति बृहस्पते गोष्ठ्यां पाणिनि प्रवृत्तया पतंजलि पाणिनि गोष्ठ्यां टी ददाति गत्वा दर्पणकारस्य अन्तः प्रवेशः लभ्यते गेट कीपर स्थानं लब्धमिति भाग्यम् नास्ति एतद् नाङ्गीक्रियते पुरुषादीनां तीक्ष्णत्वं सैनिकानां तीक्ष्णत्वम् अत्र प्रयोजनम् सैनिकाः अत्यन्तं तीव्राः सन्ति अत्यन्तं क्रूराः सन्ति इति वक्तव्ये क्रूराः शत्रु सैनिकाः प्रविशन्ति इति वक्तव्ये कुन्ताः प्रविशन्ति इति प्रयोगः कुन्तानां तीक्ष्णत्वं प्रतिपाद्य किं साधयति भवान् प्रवेशं ये कुर्वन्तः सन्ति पुरुषाः तेषाम् उग्रत्वं प्रतिपादनीयमस्ति तेषां तीक्ष्णधारावत्वं क्रौर्यं प्रतिपादनीयमस्ति ते शूलवत् यदा आक्रमणं कुर्वन्ति सर्वं छिन्दन्ति एव इति वक्तव्यमस्ति दर्पणकारः तदा उक्तवान् तदा मैक् मध्ये करेण्ट् नासीत् तस्मात् न श्रूयते पृष्ठतः सर्वे तूष्णीं भवतु इति उक्तवन्तः न श्रूयते परं करेण्ट् आगतम् अरे किम् यदा लक्ष्यार्थः भवति लक्ष्यार्थे प्रयोजनं वक्तव्यम् गंगायां घोषः इदानीं लक्ष्यार्थम् आश्रित्य प्रयोजनं वक्तव्यम् मुख्यार्थपूर्वकमेव उच्यते चेत् मुख्यार्थभङ्गः किमर्थं तव प्रश्नः भवति खलु कुन्तानां तीक्ष्णत्वं यदि प्रतिपाद्यं तर्हि अन्यथा वाक्यप्रयोगः भवेत् ईश्वरशूलाः एवं किमपि भिन्नं किमपि ईश्वरस्य शूलाः न एते अथापि उच्यते ईश्वरशूलाः एते ईश्वरस्य शूलाः न ईश्वरशूलवद्वर्तमानाः ईश्वरशूलशब्देन उच्यन्ते यथा मुखं चन्द्रः इति प्रयोगे मुखं चन्द्रः इति प्रयोगे मुखस्य सौन्दर्यमदस्ति तद् वक्तव्यमस्ति तत्र तथैव भवेत् लक्ष्यार्थरूपेण यदा स्वीक्रियते तदन्वयपूर्वकं प्रयोजनं वक्तव्यम् मुख्यार्थान्वयपूर्वकं प्रयोजनमुच्यते चेत् लक्षणस्वीकारस्य कुतः आवश्यकता भवति वाक्यस्मरणे तथैव भाति खलु इदानीम् उच्यते यत् न्यूस् मध्ये दर्श्यते स्म फुट्बाल् क्रीडा अभवत् खलु फुट्बाल् विश्वकप् फुट्बाल् क्रीडा अभवत् तत्र उच्यते स्म इदानीं गजाः फैटिंग कुर्वन्ति एवम् उच्यते स्म तत्र गजानां शक्तिप्रदर्शनं प्रयोजनं वा गजवद्वर्तमानानां पुरुषाणां महत्त्वं प्रयोजनम् एवं शूलानां तीक्ष्णत्ववर्णनं न प्रयोजनम्
सैनिका तीक्ष्ण बहु स्पष्टमस्ति खलु तर्हि दर्पणकार किमर्थमेवम् उक्तवान् तमेव पृच्छतु अरे मां मा पृच्छ किमर्थम् उक्तवान् इति मा पृच्छतु उक्तवान् उक्तं सम्यक् अस्ति वा नास्ति इति वदामि किमर्थम् उक्तवान् इति न जानामि उत्तरत्र तु कुन्तादीनाम् अतिगहनत्वं प्रयोजनम् इति उक्त्वा स्पेक्ट् भवति एवं कृतवान् दर्पणकारः स्टैल् मा प्रदर्शयति दुष्टमुक्तवान् साधु किमपि उक्त्वा स्टैल् प्रदर्शयति चेत् स्वीक्रियते उक्तमपि दुष्टमस्ति अत्र च मुख्यार्थस्य आत्मनोऽप्युपादानं मुख्यस्य अर्थस्य आत्मा अपि गृहीतः अतः मुख्यार्थः स्वयं स्वीकृतो भवति अन्ते तस्मात् उपादानलक्षण लक्षणलक्षणायां तु परस्य एव उपलक्षणम् इत्यनयोर्भेदः तत् अग्रे उच्यते लक्षणलक्षण इति अन्यः यः प्रकारः इत्यत्र अत्रापि भवति अत्रापि भवति केवलम् अन्यमर्थं सूचयित्वा विरमति स्वयम् अन्वयम् अन्तेन प्राप्नोति लक्षणलक्षण इति लक्षणं नाम केवलं सूचना लक्ष्यदर्शन अङ्कनयोः इति धातुः इयमेव अजहत्स्वार्था इति उच्यते एतत् अन्यस्मिन् शास्त्रे अन्यान्यशास्त्रेषु विभागः इत्थं भवति जहत्स्वार्थ अजहत्स्वार्थ लक्षणाया प्रकारे इत्थं भवति एतदेव न्यायादिशास्त्रेषु जहत्स्वार्थ इति उच्यते इति उक्तम् नैयायिकाः केचन गोष्ठ्याम् आसन् तेषां सन्तोषः जातः अस्माकमपि किञ्चित् जानाति अजहत्स्वार्थः इति उच्यते स्वार्थं न जहाति न त्यजति अजहत्स्वार्थः नैयायिकानां सन्तोषार्थं कृतः यतोहि किञ्चित् फ्रेण्ड्शिप् सम्पादनीयमस्ति सर्वदा खण्डनं न शोभते पुनः भवतां शास्त्रमपि मया ज्ञायते इति प्रदर्शनीयमस्ति अजहत्स्वार्थः इति उच्यते स्वार्थं न जहाति स्वार्थं न त्यजति अजहत्स्वार्थः इत्युच्यते अग्रे वदति अर्पणं स्वस्य वाक्यार्थे परस्यान्वयसिद्धये उपलक्षणहेतुत्वात् एषा लक्षणलक्षणा परस्य अन्वयसिद्धये वाक्यार्थे समग्रे वाक्यार्थे परस्य स्वभिन्नस्य अन्यस्य कस्यचित् अर्थस्य अन्वयसिद्धये अन्वयसिद्ध्यर्थं स्वस्य अर्पणम् आत्मनः समर्पणं भवति तत् केवलम् उपलक्षणहेतुत्वात् एषा लक्षणलक्षणा उपलक्षणं नाम केवलं सूचनम् इत्यर्थः उपलक्षणकारण तत्र लक्षणलक्षण लक्षणं नाम सूचनम् इत्येव अर्थः सूचनात्मिका लक्षणा उपादानात्मिका लक्षणा तत्र अस्ति अत्र केवलं सूचनात्मिका लक्षणा अस्ति वाक्यार्थे परस्य अन्यस्य अर्थस्य अन्वयसिद्ध्यर्थं स्वस्य अर्थात् मुख्यस्य अर्थस्य एव अर्पणं भवति समर्पणं भवति त्यागः भवति एतत् उपलक्षणहेतुत्वात् केवलम् अन्यस्य सूचनकारणात् न भवति व्यञ्जनावन् न भवति व्यञ्जनायाम् अर्पणं न भवति दर्शयति सम्यक् दर्शयति उपलक्षणहेतुत्वात् एषा लक्षणलक्षणा
रूढिप्रयोजनयो लक्षणलक्षणा यथा कलिङ्गस्साहसिकः सम्यक् उक्तवान् कलिङ्गस्साहसिकः अत्र लक्षणलक्षणा अस्ति कलिङ्गः साहसिकः अत्र कलिङ्गदेशः इति मुख्यार्थः लक्ष्यार्थः कलिङ्गदेशवासी साहसिकः इति जातम् अन्वयः जातः अत्र मुख्यार्थः बाधितः अस्ति न स्वीक्रियते तस्मात् अत्र वाक्यार्थः न जातः द्वितीयस्तरे वाक्यार्थः सिद्धः अत्र यदा कलिङ्गदेशवासी जनः साहसिकः इति सिद्धं तदा कलिङ्गदेशः साहसिकत्वधर्मं प्राप्नोति वा न प्राप्नोति यदा कुन्तधारिणः पुरुषाः प्रविष्टाः तदा कुन्ताः अपि प्रविष्टाः कुन्तधारिणः यदा अन्तः प्रविष्टाः तदा कुन्ताः अपि प्रविष्टाः यदा कलिङ्गदेशवासिनः साहसिकत्वधर्मयुक्ताः जाताः तदा कलिङ्गदेशः साहसिकधर्मवान् न जातः जड एव अस्ति जडपदार्थः तर्हि अत्र मुख्यार्थः पुनः इन्फ्लुएन्स् द्वारा अन्वयं न प्राप्नोति कुन्ताः प्रविशन्ति इत्यत्र शूलः पूर्वं बाधितः परमन्वयं लभते अत्र केवलम् अयम् शब्दः किं करोति इमं सूचयित्वा विरमति अन्वयप्राप्त्यर्थं पुनः ट्रै न करोति अन्वयप्राप्तिः तस्य न भवति बहु स्पष्टमस्ति खलु यदा कुन्तधारिणः पुरुषाः प्रविशन्ति तदा कुन्ताः अपि प्रविष्टाः भवन्ति केवलं कुन्ताः पूर्वं न प्रविष्टाः कुन्ताः प्रविशन्ति इति वाक्ये शूलरूपमुख्यार्थः बाधितः प्रवेशनक्रिया न शक्या किन्तु पुरुषार्थे अन्वयं प्राप्ते सति कुन्ताः प्रविष्टाः जाताः अत्र कलिङ्गसाहसिकः इति वाक्ये कलिङ्गदेशः साहसिकः इति वाच्यार्थः या प्राप्तः तत्र वाच्यार्थः बाधितः देशस्य साहसिकत्वं प्राणिधर्मः न सम्भवति तदा देशवासी जनः आश्रयाश्रयभावसम्बन्धेन अथवा संयोगसम्बन्धेन वा कलिङ्गदेशवासी जनः इति अर्थः स्वीकृतः जनस्य साहसिकत्वधर्मः सम्भवति प्राणित्वादेव जनस्य यदा साहसिकत्वधर्मः सञ्जातः सम्पन्नः तदा तद्देशस्य जडपदार्थस्य साहसिकत्वधर्मः न सिद्धः तस्य अन्वयः न भवति पुनः देशस्य अन्वयः मुख्यस्य अन्वयः न शूलस्य तु जातः उपादानम् अत्र केवलं लक्षणं नाम सूचनं कः सूचयति अयं केवलम् इमं सूचयित्वा विरमति अन्वयं न लभते अन्वयं न प्राप्नोति तत्र शूलः तमर्थं सूचयित्वा तेन साकं स्वयमपि गतः लक्षणलक्षणा प्रयोजने किं गंगायां घोषः गंगायां घोषः इत्यत्र गंगायां घोषः तत्र प्रवाहरूपी मुख्यार्थः सः बाधितः गंगा तीरे घोषः इति लक्ष्यार्थः
शीतत्वपावनत्वादयः प्रयोजनरूपार्थाः तर्हि गंगायां घोषः, गंगा प्रवाहे घोषः, गंगा तीरे घोषः। अत्र यदा घोषः तीरे स्थितः तदा प्रवाहे घोषः स्थितः इति भवति वा? न भवति। शूलः न प्रविशति, यदा पुरुषः प्रविष्टः शूलोऽपि प्रविष्टः। गंगातीरं यदा घोषाधिकरणं भवति तदा गंगा प्रवाहः घोषाधिकरणं न भवति। तर्हि किं करोति? यं गंगा प्रवाहरूपी अर्थः केवलम् इमम् अर्थं सूचयित्वा विरमति। लक्षण सूचयित्वा विरमति। भेदः अस्ति, सम्यक् उक्तः। रूढिप्रयोजनयोः लक्षणलक्षणा यथा कलिङ्गस्साहसिकः। रूढौ कलिङ्गस्साहसिकः। रूढि तत्र केवलं प्रयोजनं नास्ति। रूढिमूला लक्षणलक्षण कलिङ्गस्साहसिकः। उपादानलक्षण श्वेतो धावति। लक्षण रूढिमूला कलिङ्गस्साहसिकः। उपादानलक्षण प्रयोजनवती कुन्ताः प्रविशन्ति। प्रयोजनवती उपादानलक्षणा भवति, लक्षणलक्षणा भवति, लक्षणलक्षणा भवति गंगायां घोषः। रूढिमूला प्रयोजनवती। बहु सम्यक् विवृतमस्ति एतेन। कुत्रापि भामतीकारः अपि सम्यक् न उक्तः। दर्पणकार सम्यक् वदति। ब्रह्मसूत्रभाष्यं शङ्कराचार्यस्य ब्रह्मसूत्रभाष्यं यदस्ति तस्य व्याख्यानं कृतः वाचस्पतिमिश्रः। रूढिप्रयोजनयोः लक्षणलक्षणा यथा कलिङ्गस्साहसिकः गंगायां घोषः इति च। अनयोर्हि अत्र वाक्यद्वये अपि उदाहरणद्वये पुरुषतटयोः, पुरुषः कलिङ्गस्साहसिक इत्यत्र, तटः इत्यर्थः गंगायां घोषः इत्युदाहरणे तटयो वाक्यार्थे अन्वयसिद्धये कलिङ्ग गंगाशब्दौ आत्मानम् अर्पयत। अन्यस्य अन्वयसिद्ध्यर्थम् आत्मार्पणं कुरुतः। आत्मार्पणं करोति नाम स्वत्वं स्वकीयत्वं नाशयति, स्वकीयत्वं त्यजति, स्वकीयत्वं न रक्षति। कुन्ताः प्रविशन्ति इत्यत्र किम् अस्ति? शूलाः प्रविशन्ति इति यदा जातं तदा शूलः कुन्तधारी पुरुषान् सूचयित्वा स्वसंरक्षणमेव करोति, स्वत्वम् अन्वयं प्राप्नोति। अत एव अत्र न तथा, स्वत्वं न रक्षति। मुख्यार्थः पुरुष तटयोः वाक्यार्थे अन्वयसिद्धये कलिंग गंगा शब्दौ किं कुरुतः? आत्मानम् अर्पयतः। तस्मात् अर्पणं स्वस्य वाक्यार्थे परस्यान्वयसिद्धये उपलक्षणहेतुत्वात् एषा लक्षणलक्षणा।
उपलक्षणं नाम केवलं सूचना। अत्र पूर्वं ग्रन्थकारः उक्तवान् लक्षणलक्षणायां तु परस्य एव उपलक्षणम् इत्यनयोर्भेदः। लक्षणलक्षणा इति यः प्रकारः अस्ति तत्र परस्य वाच्यार्थभिन्नस्य अर्थस्य केवलम् उपलक्षणं सूचनं। स्वयमन्वयप्राप्तिः पुनर्नास्ति, केवलं सूचनं भवति। परस्य उपलक्षणम् इति अनयोः भेदः। उपादानलक्षणायां परं सूचयित्वा स्वयमपि अन्वयं प्राप्नोति वाच्यार्थः। लक्षणलक्षणायां केवलं परम् अन्यम् अर्थं सूचयित्वा स्वयं तूष्णीं तिष्ठति, विरमति इति अनयोर्भेदः। उपादानलक्षणलक्षणयोः अयं भेदः। जहत्स्वार्था इति अन्यत्र शास्त्रे जहत्स्वार्था इति उच्यते। एषा लक्षणलक्षणा जहत्स्वार्था, मुख्यार्थं त्यजति। मुख्यार्थस्य अन्वयः पर्यन्तवाक्यार्थे न सम्भवति, त्यक्तो भवति। अजहत्स्वार्था जहत्स्वार्था, नैयायिकाः तथैव वदन्ति। तथापि वक्तुं शक्यते जहत्स्वार्था अजहत्स्वार्था इत्यपि वक्तुं शक्यते, किन्तु साहित्यसम्प्रदाये एवं पारिभाषिकशब्दप्रयोगः। तस्मात् अयं ग्रन्थकारः साहित्यसम्प्रदायीयपारिभाषिकशब्दान् प्रयुज्य ग्रन्थं लिखितवान्। नैयायिकाः तेषां सम्प्रदायं परिपालयन्ति। तेषां गोष्ठी, तेषां शिष्याः, तेषां गुरवः कुर्वन्ति। केचन उक्तवन्तः गङ्गायां घोषः कलिङ्गसाहसिकः इति उदाहरणद्वयेन एव अस्माकम् अर्थावगमनं सम्यक् न जातं। किञ्चिदत्र कन्फ्यूषन् दृश्यते। छोटा वाक्यं दीयते सम्यक् न भवति, समीचीनं बृहत् एकं वाक्यं भवेत्, तत्र प्रदर्शयतु इति उक्तवन्तः। स्वीकरोतु। उपकृतं बहु तत्र किमुच्यते। सामान्यः नास्ति दर्पणकारः, झटिति उक्तः। उपकृतं बहु तत्र किमुच्यते, सुजनता प्रथिता भवता परं विदतदीदृशमेव सदा सखे सुखितमास्व ततः शरदां शतम्। द्रुतविलम्बितम् इति छन्दः अस्ति, तस्मिन् छन्दसि इदं पद्यम्।